श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि अथ प्रतिप्रस्थानपद्धतिः पञ्चमी प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आनृशंस्यं युयोरासीदाश्रितेश्वरवग्रहं प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आनृशंस्यं युयोरासीदाश्रितेश्वरवग्रहं भृशातुरसहोदरप्रणयखण्डनस्वैरिणा पदेन किमनेन मे वनमिहावनादिच्छता इतीव परिहाय तन्निववृते स्वयं यत्पुरा पदत्रमिदमाद्रिये धृतजगत्त्रयं रङ्गिणः दशवदनविनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा स च भरतविमर्दे सत्यसन्धस्त्वयासीत् रघुपतिपदरक्षे राजधानीं प्रयान्त्या अभ्युपेतविनिवृत्तिसाहसा देवीरङ्गपतिरत्नपादुके अत्यशेत भवती महीयसा पारतन्त्र्यविभवेन मैथिलीं अव्याहतां रघुपतेर्वहतः प्रतिज्ञाम् हंसाधिरोहणरसे विहते धरण्याः प्रादान्निवृत्य भवती मणिपादरक्षे स्पर्शं पदेन विगतव्यवधानखेदम् मन्त्राभिषेकविरहाद्भजता विशुद्धिं संस्कारवर्जनवशादभिसंस्कृतेन मूर्धानिनाय भरतो मणिपादुके त्वां रामाज्ञया विनिहितामिव राज्यलक्ष्मीं रक्षार्थमस्य जगतो मणिपादरक्षे रामस्य पादकमलं समये त्यजन्त्योः किं दुष्करं तव विभूतिपरिग्रहो वा किं वा विदेहदुहितुः कृपणा दशा सा सीतासखस्य सहसा चरणारविन्दात् भक्त्या रते कृतपदा भरतोत्तमाङ्गे आरुह्यनागमभितो भवती वितेने मायूरचामरभरं मणिरश्मिजालैः मूर्धामुकुन्दपदरक्षिणि बिभ्रतस्त्वाम् आविर्मदस्य रघुवीरमदावलस्य आमोदिभिः सपदिदानजलप्रवाहैः लेभे चिराद्वसुमती रुचिरं विलेपम् आशाः प्रसाधयितुमम्ब तदा भवत्याम् दैवादकाण्डशरदीव समुत्थितायां स्तोकावशेषसलिलाः सहसा बभूवुः साकेतयौवतविलोचनवारिवाहाः अन्ते वसन्न चरमस्य कवेः स योगी वन्यान् प्रगृह्य विविधानुपदाविशेषान् आतस्थुषीं रघुकुलोचितमौपवाह्यम् प्रत्युज्जगाम भवतीं भरतोपनीतां मातस्त्वदागमनमङ्गलदर्शिनीनां साकेतपक्ष्मळदृशां चटुलाक्षिभृङ्गैः जातानि तत्र सहसा मणिपादरक्षे वातायनानि वदनैः शतपत्रितानि साकेतसीम्नि भवती मणिपादरक्षे माङ्गल्यलजनिकरैरवकीर्यमाणा कीर्तिस्वयंवरपतेर्भरतस्य काले वैवाहिकी जननिवह्नि शिखे वरेजे छत्रेन्दुमण्डलवती मणिपादुके त्वं व्याधूतचामरकलापशरप्रसूना सद्यो बभूविथ समग्रविकासहेतुः साकेतपौरवनितानयनोत्पलानां प्रैक्षन्तवक्त्रैर्मणिपादरक्षे
शत्रुञ्जयं शैलमिवाधिरूढां रामाभिधानप्रतिपन्नहर्षैः उत्तानितैरुत्तरकोसलास्त्वां द्रष्टुं तदा राघवपादरक्षे सीतामिव त्वां विधिवर्तमानाम् आसन्नयोध्यापुरसुन्दरीणाम् औत्सुक्यलोलानि विलोचनानि आस्थाय तत्र स्फुटबिन्दुनादं स्तम्भे रमं तादृशसन्निवेशम् अदर्शयस्त्वं पुरमध्यभागे पादावनि त्वत्प्रणवाश्रयत्वं दशग्रीवस्तम्भे रमदलनदुर्दान्तहृदये विहारस्वाच्छन्द्यात् विशतिरघुसिंहे वनभुवं स्ववात्सल्यक्रोडीकृतभरतशाबेव भवती निराबाधां पादावनिन विजहौ कोसलगुहां कैकेयी वरदा न दुर्दिन निरालोकस्य लोकस्य यत् त्राणार्थं भरतेन भव्यमनसा साकेतमानीयता रामत्यागसहैरसह्यविरहं रङ्गक्षितीन्द्रस्य तत् पादत्राणमनन्यतन्त्रफणितेरापीडमीडीमहि समुपस्थिते प्रदोषे सहसा विनिवृत्य चित्रकूटवनात् अभजत पुनर्जनपदं वत्सं धेनुरिव पादुके भवती समुपस्थिते प्रदोषे सहसा विनिवृत्य चित्रकूटवनात् अभजत पुनर्जनपदं वत्सं धेनुरिव पादुके भवती इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रतिप्रस्थानपद्धतिः पञ्चमी कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।